ॐ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमो विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्निति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। नमस्ते। हरे कृष्ण। हरे कृष्ण माता जी। धन्यवाद। अहम महिला, वयम महिलाः। अहम गायिका, वयम गायिकाः। भवान् पुरुषः, भवन्तः पुरुषाः। भवान् भवन्तः, भवान् पुरुषः, भवन्तः पुरुषाः। भवान् गायकः, भवान् गायकः, भवन्तः गायकाः। छात्रः, भवान् छात्रः, भवन्तः भवन्तः छात्राः। छात्राः। सम्यक्। सहोदरः, भवान् सहोदरः, भवान् सहोदरः, भवन्तः भवन्तः सहोदराः। सहोदराः। जनकः, भवान् जनकः, भवान् जनकः, भवन्तः भवन्तः जनकाः। जनकाः। पुत्रः, भवान् पुत्रः, भवान् पुत्रः, भवन्तः पुत्रः। भवान् पुत्रः, भवन्तः पुत्राः। नर्तकः, भवान् नर्तकः, भवन्तः नर्तकाः। वैद्यः, भवान् वैद्यः, भवान् वैद्यः, भवन्तः भवन्तः वैद्याः। भवान् छात्रः, भवन्तः छात्राः। वैशाली भगिनी। गायकः, भवान् गायकः, भवन्तः गायकाः। सम्यक्। सोनाली भगिनी। नर्तकः, भवान् नर्तकः, भवन्तः नर्तकः। बालकः, बालकाः। नर्तकः, नर्तकः, नर्तक्यः, बालकः, बालकाः। नर्तकः, नर्तकाः। भवान् नर्तकः, भवन्तः नर्तकाः। सम्यक्। बालकः, भवान् बालकः, बालकः, भवन्त्याः बालकः। भवान् भवन्तः, भवान् भवन्त्यः, भवा भवन्त्यः, भवन्तः। भवन्तः, पुनः भवान् भवन्तः, बालकः, भवान् बालकः, भवन्तः बालकः, भवान् बालकः, बालकः, भवन्तः बालकः, बालकाः, बालकः बालकाः। सम्यक्, उत्तमम्। दीपाली भगिनी। सहोदरः, भवान् सहोदरः, भवान् सहोदरः, भवन्तः सहोदराः। उत्तमम्। वैद्यः, ईशा भगिनी। भवान् वैद्यः, भवन्तः वैद्याः। पुत्रः, भवान् पुत्रः, भवन्तः पुत्राः। सम्यक्। भवान् भवन्तः। मौलिक। छात्रः,
हरे कृष्ण माता जी। हरे कृष्ण। छात्रः, भवान् छात्रः, भवान् छात्राः, पुनः भवान् छात्रः। मौलिक भवान् छात्रः, वदतु। भवान् छात्रः, भवान् छात्राः, भवान्, भवन्तः, वदतु। भवान्, भवन्तः छात्राः, सम्यक्। भवान् नर्तकः, छात्रः, भवतः छात्रः, भवान् नर्तकः, भव भवान् नर्तकः, भवान् नर्तकाः, भवन्तः नर्तकाः। राघवेन्द्र महोदय, वाक्यं भवान्, भवन्तः। भवान् छात्रः भवन्तः छात्राः। सम्यक्। रञ्जनी भगिनी, वाक्यं भवान्, भवन्तः। भवान् वृद्धः, भवन्तः वृद्धाः। भवन्तः, भवन्त्यः न, भवन्तः। भवन्तः वृद्धाः, वृद्धाः। वृद्धाः। पुनः भवान्, भवान् वृद्धः, भवन्तः वृद्धाः। सम्यक्। पुनः भगिनी। भवान् वाक्यं गायकः, भवन्तः गायकाः। गौरीशङ्कर महोदय अस्ति वा? अनुषा भगिनी। भवान् वृद्धः, भवन्तः वृद्धाः। सम्यक्। दानिका भगिनी, अनुषा भगिनी वदतु। Mataji, I was not there in last class. I'm trying to figure out. दानिका भगिनी। भवान् सहोदरः, भवन्तः सहोदराः। सम्यक्। भवान्, भवन्तः। अरविन्द महोदय। भवान् जनकः, भवन्तः जनकाः। सम्यक्, स्पष्टं। भवान्, भवन्तः। भवान् जनकः, भवन्तः जनकाः। भवान् छात्रः, भवन्तः छात्राः। भवान् गायकः, भवन्तः गायकाः। भवान् पुरुषः, भवन्तः पुरुषाः। सोनाली भगिनी, भवती महिला, भवती ईशा भगिनी, दानिका भगिनी, अनुषा भगिनी, अपूर्वा भगिनी, भवत्यः महिलाः। भवती, भवत्यः। भवती महिला, भवत्यः महिलाः। भवती, भवत्यः। बालिका, भवती बालिका, भवत्यः बालिकाः। छात्रा, भवती छात्रा, भवत्यः छात्राः। भवती, भवत्यः। वदतु। भवती, भवत्यः। भवती, भवती, भवत्यः। भवत्यः। भवती भवत्यः भवती भवत्यः भवत्यः। गायिका, भवती भवती गायिका, गायिका भवत्यः गायिकाः। गायिकाः। बालिका, सम्यक्। भवती बालिका, भवत्यः भवत्यः बालिकाः। महिला, भवती महिला, भवत्यः महिलाः। छात्रा, भवती छात्रा, भवत्यः छात्राः। गायिका, भवती गायिका, गायिका, गायिकाः। जननी, भवती जननी, भवत्यः जनन्यः। जनन्यः। भवत्यः जनन्यः। भवत्यः जनन्यः। नर्तकी, भवती नर्तकी, भवत्यः नर्तक्यः। सम्यक्। सहोदरी, भवती सहोदरी, भवत्यः सहोदर्यः। पुत्री, भवती भवत्यः पुत्र्यः। उत्तमम्। भवती पुत्री, भवत्यः पुत्र्यः। भवती महिला, भवत्यः महिलाः। जयकुमार महोदय, वाक्यं भवती, भवत्यः। भवती पुत्री, भवत्यः पुत्र्याः। पुत्र्यः, सम्यक्। पुत्र्यः।
सम्यक् अरविन्द महोदय भवती अध्यापिकाः भवत्यः अध्यापिकाः अध्यापिका अध्यापिकाः पिकाः सः भवती पुनः भवती भवती अध्यापिका भवत्यः अध्यापिकाः सम्यक् राघवेन्द्र महोदय भवती जननी भवत्या जनन्याः भवत्यः जनन्यः जनन्यः पुनः भवती जननी भवत्यः जनन्यः भवत्यः जनन्यः सम्यक् अनन्त महोदय भवती लिखतु भवत्याः लिखन्तु भवती महिला भवत्यः महिलाः भवती नर्तकी भवत्यः नर्तक्यः नर्तक्या नर्तक्यः नर्तक्या भवती नर्तकी भवती भवत्याः नर्तक्या भवत्याः नर्तक्याः न भवत्याः भवत्यः नर्तक्याः एंड लिखतु भवत्यः नर्तक्यः या भवती लिखतु तदग्रे आगच्छति इदानीं पुस्तकं मास्तु कृपया सम्यक् शृणोतु वदतु पुस्तकं मास्तु ओके भवती गायिका भवत्यः गायिकाः वदतु भवती गायिका भवत्याः गायिकाः पुस्तकं मास्तु महोदय कृपया ईशा भगिनी भवती भवत्यः भवती जननी भवत्यः जनन्याः भवत्यः जनन्यः सम्यक् सोनाली भगिनी भवती बालकः बालिका भवती बालिका भवती बालिका भवत्य बालिकाः सम्यक् भवती बालिका भवत्यः बालिकाः सम्यक् मौलिक भवती भवती बालिका भवत्याः बालिकाः सम्यक् अनुषा भगिनी भवती जननी भवत्यः जनन्यः सम्यक् भवती सहोदरी भवत्याः सहोदर्याः भवत्यः सहोदर्यः सहोदर्याः सम्यक् उत्तमं स्पष्टं भवती भवत्यः वदन्तु भवती भवत्यः भवती भवत्यः भवान् भवन्तः भवान् भवन्तः भवती भवत्यः भवती भवत्यः भवान् भवान् भवन्तः भवती भवती भवत्यः भवान् भवन्तः भवती भवत्यः भवत्यः भवान् भवन्तः भवती भवत्यः भवान् भवन्तः भवती भवत्यः भवान् भवन्तः भवती भवत्यः एकवारं वदतु ईशा भगिनी भवान् भवन्तः भवान् भवन्तः भवती भवत्यः गायकः गायिका भवान् गायकः भवान् गायकः भवन्तः गायकाः भवती गायिका भवत्यः गायिकाः सम्यक् उत्तमं भवान् भवन्तः भवती भवत्यः अनन्त महोदय भवान् भवन्तः वदतु भवान् भवन्तः भवती भवत्यः सम्यक् ईश्वरी भगिनी भवान् भवन्तः भवन्तः भवती भवत्यः सम्यक् राघवेन्द्र महोदय भवान् भवन्तः भवान् भवन्तः भवती भवत्यः सम्यक् रञ्जनी भगिनी भवान् भवन्तः भवती भवत्यः वेङ्कट महोदय भवान् भवन्तः भवती भवत्यः अनुषा भगिनी बालकः भवान् भवन्तः भवान् भवन्तः
भवति भवत्यः सम्यक् पूर्णं भगिनि भवान् भवन्तः भवत्यः भवान् भवन्तः भवती भवत्यः दीपाली भगिनी अस्ति भवान् भवन्तः भवती भवत्यः सम्यक् मौलिक भवान् भवन्तः भवान् भवती भवत्यः भवति भवत्याः पुनः भवान् भवन्यः भवति भवत्याः भवान् भवन्तः भवती भवत्यः वदतु भवान् भवन्तः भवन्यः भवति भवान् भवन्तः भवति भवत्याः भवती भवत्यः भवान् भवन्तः भवती भवत्यः वाक्यम् भवान् पठतु भवान् लिखतु भवान् खादतु भवान् गच्छतु भवान् खादतु भवन्तः खादन्तु भवान् पठतु भवन्तः पठन्तु पठतु पठन्तु लिखतु लिखतु लिखन्तु गच्छतु गच्छतु गच्छन्तु वदतु वदतु वदन्तु वदन्तु वदतु वदन्तु वदतु वदतु वदन्तु वदन्तु पठतु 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 पठन्तु लिखतु लिखतु लिखन्तु पाठयतु पाठयतु पाठयन्तु आगच्छतु आगच्छतु नमतु नमतु नमन्तु नमन्तु मिलतु मिलतु पृच्छतु पृच्छन्तु कथयतु कथयन्तु पिबतु पिबन्तु खादतु खादन्तु गच्छतु गच्छन्तु क्रीडतु क्रीडन्तु तरतु तरन्तु धावतु धावन्तु चलतु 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 चलन्तु चालयतु चालयन्तु उत्पततु पततु पतन्तु नयतु नयन्तु नयन्तु नयतु नयन्तु आनयतु आनयन्तु नृत्यतु पश्यतु गायतु ध्यायतु अनुभवतु अवगच्छतु भवतु वसतु उत्तिष्ठतु उपविशतु आह्वयतु उद्घाटयतु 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 कर्तयतु
कर्तयतु कर्तयन्तु पचतु पचन्तु पचतु पचन्तु परिवेशयतु परिवेशयन्तु प्रक्षालयतु प्रक्षालयन्तु पूरयतु पूरयन्तु इच्छतु इच्छन्तु इच्छन्तु सूचयतु सूचयन्तु स्मारयतु स्मारयन्तु स्मरतु स्मरन्तु चिन्तयतु चिन्तयन्तु स्थापयतु धारयतु प्रेषयतु हसतु प्रीणयतु रचयतु द्वेषयतु निन्दतु ताडयतु तर्जयतु दूषयतु त्यजतु त्यजतु त्यजन्तु अटतु सम्यक् उत्तमं पठतु पठन्तु लिखतु लिखन्तु रंजनी भगिनी पठतु पठन्तु ईश्वरी भगिनी लिखतु लिखन्तु अनंत महोदय वदतु वदन्तु अरविंद महोदय खादतु खादन्तु मौली गच्छतु सोनाली भगिनी आगच्छतु आगच्छन्तु ईशा भगिनी उपविशतु उपविशन्तु उत्तिष्ठतु उत्तिष्ठन्तु दीपाली भगिनी मिलतु मिलन्तु जयकुमार महोदय नमतु नमन्तु सम्यक् पठतु पठन्तु वाक्यं भवान् पठतु भवन्तः पठन्तु भवती पठतु भवत्यः पठन्तु लिखतु भवान् लिखतु भवन्तः लिखन्तु भवती लिखतु भवत्यः लिखन्तु वदतु भवान् वदतु भवन्तः वदन्तु भवती वदतु भवन्तः भवत्यः वदन्तु सम्यक् भवान् भवन्तः भवती भवत्यः भवान् भवन्तः भवती भवत्यः सम्यक् पठतु भवान् पठतु पठतु भवती पठतु भवत्यः पठन्तु पुनः भवान् पठतु भवन्तः पठतु भवन्तः भवत्यः पठन्तु वदतु
भवान् वदतु भवान् वदतु भवन्तः वदन्तु भवती वदतु वदन्तु भवत्यः वदन्तु नमतु भवान् नमतु नमतु भवन्तः भवन्तः नमन्तु नमन्तु भवती भवत्यः नमन्तु नमन्तु भवत्यः नमन्तु सम्यक् उत्तमं वैशाली भगिनी मिलतु भवान् मिलतु भवान् मिलतु भवन्तः मिलन्तु भवती मिलतु भवत्यः मिलन्तु सम्यक् रञ्जनी भगिनी पठतु भवान् पठतु भवन्तः पठन्तु भवती पठन्तु भवत्यः पठन्तु पुनः भवान् पठतु भवान् पठतु भवन्तः पठन्तु भवती पठन्तु भवती पठतु भवन्त्यः पठन्तु पुनः भवती पठतु भवती पठन्तु भवत्यः पठन्तु भवत्यः पठन्तु भवती भवती पठतु भवत्यः पठन्तु सम्यक् मन्दं मन्दं वदामः धावनं मास्तु त्वरा नास्ति समयः अस्ति अरविन्द महोदय वदतु एकं क्रियापदं स्वीकरोतु भवान् खादतु भवन्तः खादन्तु भवती खादतु भवत्यः खादन्तु सम्यक् धनिका भगिनी भवान् लिखतु भवन्तः लिखन्तु भवती लिखतु भवन्त्यः लिखन्तु भवान् भवन्तः भवती भवत्यः भवन्त्यः न भवत्यः सम्यक् ईशा भगिनी भवान् अटतु भवन्तः अटन्तु भवती अटतु भवत्यः अटन्तु सम्यक् ईश्वरी भगिनी भवान् पिबतु भवन्तः पिबन्तु भवती पिबतु भवत्यः पिबन्तु सम्यक् अनन्त महोदय भवान् लिखतु भवन्तः लिखतु भवती पुनः भवान् लिखतु लिखतु भवत्याः लिखतु भवती पुनः लिखतु भवान् भवन्तः पुस्तकं मास्तु भवान् भवन्तः भवती भवत्यः भवान् भवन्तः भवती भवत्यः लिखतु लिखन्तु भवान् लिखतु भवन्तः लिखन्तु भवती लिखतु भवत्यः लिखन्तु सम्यक् कः क्लेशः भवान् भवन्तः भवती भवत्यः सम्यक् राघवेन्द्र महोदय भवान् चलतु भवन्तः चलन्तु भवती चलतु भवत्यः चलन्तु सम्यक् जयकुमार महोदय भवान् पिबतु भवन्तः पिबन्तु भवती पिबतु भवत्यः पिबन्तु उत्तमं दीपाली भगिनी भवान् गच्छतु भवन्तः गच्छन्तु भवती गच्छतु भवत्याः गच्छन्तु भवती गच्छतु भवत्यः गच्छन्तु एकवारं कर्तनं करोतु कर्तयतु भवत्यः गच्छतु भवत्यः एवं अभिनयं करोतु एकवारं भवत्यः गच्छतु गच्छन्तु गच्छन्तु सम्यक् उत्तमं मौलिक
भवान् भवन्तः भवान् वदतु भवान् वदतु भवती वदतु भवत्यः वदत्यः भवान् वदतु भवन्तः भवान् वदन्तु वदतु भवती भवन्तः वदन्तु भवती वद भवान् वदतु भवन्त्यः वदन्तु भवत्याः नहीं भवती वदतु भवानी भवती वदतु भवत्यः वदन्तु भवन्ति वदन्तु सम्यक् सोनाली भगिनी भवान् पिबतु भवत्यः पिबन्तु पुनः भवान् भवन्तः भवन्तः भवान् पिबतु भवन्तः पिबतु पिबन्तु पिबन्तु भवती पिबन्तु भवत्या पिबन्ति पिबन्तु भवती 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 पिबति भवती पिबतु भवती पिबतु भवत्याः सम्यक् भवत्याः सम्यक् पिबन्तु सम्यक् भवान् पिबतु भवन्तः पिबन्तु भवती पिबतु भवत्यः पिबन्तु पुनः भगिनी भवान् लिखतु भवन्तः लिखन्तु भवती लिखतु भवत्यः लिखन्तु सम्यक् उत्तमं वेङ्कट महोदय अस्ति वा अन्य ये न उक्तवन्तः कृपया अनम्यूट् कृत्वा वदन्तु वैशाली भगिनी वदतु भवान् वेङ्कट एकनिमिषं वैशाली भगिनी वेङ्कट महोदय वदतु भवान् वदन्तु भवन्तु वदन्तु भवती वदन्तु भवत्यः वदन्तु भवान् वदतु भवन्तः वदन्तु भवती वदन्तु भवती वदतु भवत्यः वदन्तु सम्यक् वैशाली भगिनी भवान् खादतु भवन्तः खादतु भवान् खादतु भवन्तः खादन्तु भवती खादतु भवत्यः खादन्तु सम्यक् अनीश महोदय भवान् ध्यायतु भवन्तः ध्यायन्तु भवती ध्यायतु भवत्यः ध्यायन्तु सम्यक् अपूर्वा भगिनी अस्ति वा हरिबलरामदास महोदय अस्ति अपूर्वा भगिनी वदतु भवान् क्रीडतु भवन्तः क्रीडन्तु भवती क्रीडतु भवत्यः क्रीडन्तु सम्यक् उत्तमं हरिबलरामदास महोदय भवान् लिखतु भवत्यः लिखतु भवान् भवन्तः भवान् लिखतु भवन्त्यः लिखतु भवन्तः भवती लिखतु भवन्तः ओके भवान् लिखतु भवन्त्यः लिखतु भवती लिखतु भवत्यः लिखतु भवान् लिखतु भवन्तः लिखन्तु भवती लिखतु भवत्यः लिखन्तु सम्यक् रूपाली भगिनी रूपाली खन्ना भगिनी अस्ति वा अन्य कोऽपि वक्तुम् इच्छति वा अनुषा भगिनी वदतु भवान् खादतु भवन्तः खादन्तु भवती खादतु भवत्यः खादन्तु सम्यक् उत्तमम् पठति बालकः पठति बालकाः पठन्ति अहं पठामि वयं पठामः भवान् पठतु भवन्तः पठन्तु
भवती पठतु भवत्यः पठन्तु लिखति बालकः लिखति बालकाः लिखन्ति अहं लिखामि वयं लिखामः भवान् लिखतु भवन्तः लिखन्तु भवती लिखतु भवत्यः लिखन्तु सम्यक् वदति बालकः वदति बालकाः वदन्तः वदति वदन्ति बालकः वदति बालकाः अस्तु वदति वदन्ति वदतु वदति वदन्ति वदामि वदामः वदतु वदन्तु लिखति लिखति लिखन्ति लिखामि लिखामः लिखतु लिखन्तु लिखान्तु न लिखन्तु पठति पठति पठन्ति पठामि पठामः पठतु पठन्तु खादति खादामः खादन्तु सम्यक् वदति वदति वदन्ति वदामि वदामः वदतु वदन्तु वदतु वदन्तु सम्यक् लिखति लिखति लिखामि लिखामः लिखतु लिखन्तु गच्छति गच्छति गच्छन्ति गच्छन्तु सम्यक् उत्तमम् ईश्वरी भगिनी पठति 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 पठन्ति पठामि पठामः पठतु पठन्तु सम्यक् अनन्त महोदय खादति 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 खादामः नो खादति खादन्ति खादति खादन्ति खादामि खादामः खादतु खादन्तु and उत्तमं रञ्जनी भगिनी वदति वदति वदन्ति वदामि वदामः वदतु वदन्तु उत्तमं सोनाली भगिनी पठति पठति पठान्ति पठामि आमाः पठति पठन्ति पठामि पठामः पठतु पठतु पठन्तु पठन्तु सम्यक् खादति तानिका भगिनी खादति खादन्ति खादामि खादामः खादातु खादन्तु सम्यक् राघवेन्द्र महोदय नमति नमति नमन्ति नमामि नमामः नमतु नमन्तु दीपाली भगिनी मिलति मिलति मिलन्ति मिलामि मिलामः मिलन्तु मिलन्तु then मिलतु मिलन्तु मिलतु मिलन्तु करेक्ट सम्यक् जयकुमार महोदय लिखति लिखति लिखन्तु लिखामि लिखामः लिखतु लिखन्तु सम्यक् पुनः लिखति लिखन्तु लिखति लिखन्ति लिखन्तु लिखति लिखति लिखन्ति लिखामि लिखामः
लिखतु लिखन्तु। सम्यक्, उत्तमं। माधुरी भगिनी पिबति वदति। पिबति पिबति, सम्यक्। पिबन्ति हम्म, पिबामि पिबामः पिबतु पिबन्तु। सम्यक्, उत्तमम्। अन्ये ये वक्तुम् इच्छन्ति कृपया अन्म्यूट् कृत्वा वदन्तु। पूनम भगिनी, वैशाली भगिनी, अनुषा, अनीश महोदय वदतु। अनीश महोदय। अनुभवति अनुभवन्ति अनुभवामि अनुभवामः अनुभवतु अनुभवन्तु। सम्यक्, वैशाली भगिनी गायति गायन्ति गायतु गायन्तु गायति गायामि गायन्ति गायामि गायामि गायामः गायतु गायन्तु। सम्यक्, उत्तमम्। अपूर्वा भगिनी पचति पचन्ति पचामि पचामः पचतु पचन्तु। सम्यक्। पूनम भगिनी क्रीडति क्रीडन्ति क्रीडामि क्रीडामः क्रीडतु क्रीडन्तु। सम्यक्। वाक्यं वदामः। पठति बालकः पठति बालकाः पठन्ति। अहं पठामि वयं पठामः। भवान् पठतु भवन्तः पठन्तु। भवती पठतु भवत्यः पठन्तु। सर्वे वदन्तु। वदति बालकः वदति बालिकाः वदन्ति अहं वदामि वयं वदामि वदामः भवान् भवान् पठतु भवान् भवन्तः वदन्तु भवती वदन्ति वदतु भवत्याः वदन्तु वदन्तु सम्यक्। भवान् वदतु भवन्तः भवती वदन्तु। भवती वदतु वदन्तु भवत्यः वदन्तु। सम्यक्। भवती वदतु भवत्यः वदन्तु। उत्तमं, सम्यक्। जयकुमार महोदय पठति बालक पठति बालकाः पठन्ति। अहं पठामि वयं पठामः। भवान् पठतु भवन्तः पठन्तु। भवती पठतु भवन्त्यः पठन्तु। भवान् पठतु भवन्तः पठन्तु। भवती पठतु भवन्त्यः पठन्तु। भवती भवत्यः भवती पठति भवत्यः पठन्तु। भवती पठतु भवत्यः पठन्तु। सम्यक्। सोनाली भगिनी वदति बालकः वदति बालक वदति बालिका वदन्ति अहं वदामि वयं वदामः भवान् वदतु भवन्त्यः वदन्ति भवन्तु। ओके। भवती वदतु भवती वदतु भवत्यः वदन्ति वदतु वदन्तु। सम्यक्। अरविन्दो महोदय एकं क्रियापदं स्वीकरोतु। अष्टवाक्यं। बालकः खादति बालकाः खादन्ति अहं खादामि वयं खादामः। भवान् खादतु भवन्तः खादन्तु। भवती खादतु भवन्त्यः खादन्तु। पुनः भवान् खादतु भवन्तः खादन्तु। भवान् खादतु भवन्तः खादन्तु। भवती खादतु भवत्यः खादन्तु। सम्यक्। रञ्जनी भगिनी
बालकः पिबति बालकाः पिबन्ति अहं पिबामि वयं पिबामः भवान् पिबतु भवन्तः पिबन्तु भवती पिबतु भवत्यः पिबन्तु। उत्तमं, सम्यक्। दानिका भगिनी। बालिका गच्छति, बालिकाः गच्छन्ति, अहं गच्छामि, वयं गच्छामः, भवान् गच्छतु, भवन्तः गच्छन्तु, भवती गच्छतु, भवत्याः गच्छन्तु। उत्तमं, सम्यक्। अनुषा भगिनी। हाँ, अन्ये ये वक्तुम् इच्छन्ति कृपया। बालकः बालकः पठति हम्म। बालकः पठति बालकः पठन्ति मम बालकः बालकाः बालकः पठति बालकाः पठन्ति अहं अहं पठामि वयं पठामः भवान् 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 पठतु भवन्तः पठन्तु हम्म। भवती पठतु भवत्यः पठन्तु। उत्तमं, सम्यक्। अपूर्वा भगिनी। जननी पचति जनन्यः पचन्ति अहं पचामि वयं पचामः भवान् पचतु भवन्तः पचन्तु भवती पचतु भवत्यः पचन्तु। सम्यक्। वेङ्कट महोदय अस्ति वा? अनीश पाण्डे महोदय। पुत्री स्मरति पुत्र्यः स्मरन्ति अहं स्मरामि वयं स्मरामः भवान् स्मरतु भवन्तः स्मरन्तु भवती स्मरतु भवत्यः स्मरन्तु। उत्तमं। हरिवरराम महोदय। हाँ, बालकः आगच्छति बालकाः आगच्छन्ति अहम् आगच्छामि वयम् आगच्छामः भवतः आगच्छतु भवान् आगच्छतु भवन्तः आगच्छन्तु भवती आगच्छतु भवत्यः आगच्छन्तु। उत्तमं, सम्यक्। ईश्वरी भगिनी। बालकः नमति बालकाः नमन्ति अहं नमामि वयं नमामः भवान् नमतु भवन्तः नमन्तु भवती नमतु भवत्यः नमन्तु। उत्तमम्। अनन्तरं बालकाः लिखति बालका लिखति बालकाः लिखन्ति अहं लिखामि वयं लिखामः भवान् लिखतु भवन्तः लिखामः भवन्तः लिखन्तु भवती लिखतु भवत्यः लिखन्तु। उत्तमं, सम्यक्। मौलिक भवान् गच्छति भवती गच्छति अहं गच्छामि भवान् गच्छतु भवन्तः गच्छन्तु भवती गच्छतु भवन्त्यः गच्छन्तु
भवत्यः गच्छन्तु सम्यक् पूनम भगिनी बालकः खादति बालकाः खादन्ति अहं खादामि वयं खादामः खादामि मुखम् उद्घाटयामः खादामि खादामः खादामि वयं खादामः खादामः न खादामः खादामः भवान् खादतु भवन्तः खादामि भवान् खादतु भवन्तः खादन्तु खादन्तु सम्यक् खादन्तु भवती खादतु भवत्यः खादन्तु खादन्तु सम्यक् उत्तमम् अन्य कः वक्तुमिच्छति कृपया हस्तमुन्नयतु नो चेत् अन्म्यूट् कर्तुम् अनुमतिः अस्ति अन्म्यूट् करोतु वदतु ये न उक्तवन्तः स्पष्टं किल बालकः पठति बालकाः पठन्ति अहं पठामि वयं पठामः वयं पठामः भवान् पठतु भवन्तः पठन्तु भवान् पठतु भवन्तः पठन्तु भवती भवती पठतु भवत्यः पठन्तु सम्यक् गृहे अभ्यासं कुर्मः वा कानिचन विशेषक्रियापदानि सन्ति तत्र रूपं किञ्चित् भिन्नं भवति शक्नोति शक्नोति एकनिमिषम् शक्नोति शक्नोति शक्नुवन्ति शक्नोमि शक्नुमः शक्नोतु शक्नुवन्तु अरविन्द महोदय रूपं वदतु शक्नोति शक्नोति शक्नुवन्ति शक्नोमि शक्नुमः शक्नोतु शक्नुवन्तु वाक्यं बालकः शक्नोति बालकः शक्नोति बालकाः शक्नुवन्ति अहं शक्नोमि वयं शक्नुमः भवान् शक्नोतु भवन्तः शक्नुवन्तु भवती शक्नोतु भवत्यः शक्नुवन्तु सम्यक् उत्तमं शक्नोति शक्तिः अस्ति सामर्थ्यमस्ति शक्तिः अस्ति शक्नोति उत्तमं वैशाली भगिनी करोति पठतु करोति करोति कुर्वन्ति करोमि कुर्मः करोतु कुर्वन्तु कुर्वन्तु वाक्यं बालकः करोति बालकाः कुर्वन्ति अहं करोमि वयं कुर्मः भवान् करोतु भवन्तः कुर्वन्तु भवती करोतु भवत्यः कुर्वन्तु सम्यक् पुनः भगिनी स्वीकरोति स्वीकरोति स्वीकुर्वन्ति स्वीकरोमि स्वीकुर्मः स्वीकरोतु स्वीकुर्वन्तु वाक्यं बालकः स्वीकरोति बालकाः स्वीकुर्वन्ति अहं स्वीकरोमि वयं स्वीकुर्मः भवान् स्वीकरोतु भवन्तः स्वीकुर्वन्तु भवती स्वीकरोतु भवत्यः स्वीकुर्वन्तु सम्यक् उत्तमं स्वीकरोति स्वीकरोति उत्तमं शृणोति रञ्जनी भगिनी शृणोति शृणोति शृण्वन्ति शृणोमि शृण्मः शृणुमः शृणोतु शृण्वन्तु शृणोति श्रवणं करोति शृणोति बालकः शृणोति बालकाः शृण्वन्ति अहं शृणोमि वयं शृणोमः
भवान् शृणोतु भवन्तः शृण्वन्तु भवती शृणोतु भवत्यः शृण्वन्तु उत्तमं सोनाली भगिनी जानाति जानाति जानान्ति जानामि जानीमः जानीमः जानातु जानन्तु सम्यक् वाक्यं बालक जानाति बालकाः जानन्ति अहं जानामि वयं जानीमः भवान् जानातु भवन्तः जानन्तु भवती जानातु जानन्तु भवत्यः जानन्तु पुनः भवती जानातु भवत्यः जानन्तु भवत्यः जानन्तु सम्यक् ईश्वरी भगिनी अस्ति अस्ति सन्ति अस्मि स्मः अस्तु सन्तु बालकः अस्ति बालकाः सन्ति अहम् अस्मि वयं स्मः भवान् अस्तु भवन्तः सन्तु भवती अस्तु भवत्यः सन्तु सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् सर्वे भवन्तु सुखिनः भवन्तु सर्वे सन्तु निरामयाः अस्तु सन्तु सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु पश्यन्तु सम्यक् अनंत महोदय अस्ति वा जयकुमार महोदय ददाति जयकुमार महोदय ददाति ददत्त ददामः ददामः ददातु अहं वदामि अनुवदतु ददाति ददाति ददति ददति ददामि ददामि ददमः दद्मः ददातु ददातु ददतु ददतु वाक्यं बालक ददात बालकः ददाति बालक ददाति बालकाः ददति बालकाः ददति अहं ददामि वयं दद्मः वयं दद्मः भवान् ददातु भवन्तः ददतु सम्यक् भवती ददातु भवत्यः ददतु उत्तमं सम्यक् ददाति स्वीकरोति सम्यक् उत्तमं गृह्णाति ईशा भगिनी गृह्णाति आरक्षकः अस्ति चोरः अस्ति आरक्षकः गृह्णाति चोरं गृह्णाति गृह्णाति गृह्णन्ति गृह्णामि गृह्णुमः गृह्णीमः गृह्णीमः गृह्णातु गृह्णन्तु बालकः गृह्णाति बालकाः गृह्णन्ति अहं गृह्णामि वयं गृह्णीमः भवान् गृह्णातु भवन्तः गृह्णन्तु भवती गृह्णातु भवत्यः गृह्णन्तु सम्यक् उत्तमं क्रीणाति क्रीणाति क्रीणन्ति क्रीणाति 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 क्रीणन्ति क्रीणामि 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 क्रीणीमः क्रीणातु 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 क्रीणातु
क्रीणन्तु क्रीणन्तु वाक्यं बालक क्रीणाति बालका क्रीणन्ति अहं क्रीणामि वयं क्रीणामि क्रीणीमः वयं क्रीणीमः भवान् क्रीणातु भवन्तः क्रीणन्तु भवती क्रीणातु भवत्याः क्रीणन्तु भवत्यः क्रीणन्तु क्रीणन्तु क्रीणाति क्रीणन्ति क्रीणामि क्रीणीमः क्रीणातु क्रीणन्तु सम्यक् दानिका भगिनी रोदिति रोदिति रुदन्ति रुदन्ति रोदिनि रोदिनि रुदिमः रुदिमः रोदितु रुदन्तु रुदन्तु वाक्यं बालकः रोदिति बालकाः रुदन्ति अहं रोदिमि वयं रुदिमः भवान् रोदितु भवन्तः रुदन्तु उत्तमम् भवती रोदितु भवत्यः रुदन्तु सम्यक् उत्तमम् विशेष क्रियापदानि करोतु कुर्वन्तु गृहे अभ्यासं कुर्वन्तु करोति कुर्वन्ति करोमि कुर्मः पुनः श्वः पुनः अभ्यासं कुर्मः करोति कुर्वन्ति करोमि कुर्मः करोतु कुर्वन्तु सम्यक् शान्तिमन्त्रम् उक्त्वा समापयामः अनन्तरं भाषणं कुर्मः ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः धन्यवादः हरे कृष्ण